देवाभागं यथा पूर्वे सञ्जानाना उपासते समानो मन्त्रः समिति समानी समानं मनसः चित्तमेषां समानं मन्त्रम् अभिमन्त्रये वः समानेन वो हविषा जुहोमि समानिव आहुतिः समान हृदयानि वः समानमस्तु वो मनो यथा वसुहसति। ओम शांति शांति शांति। सर्वेभ्यः नमस्कारः माता। ధన్యవాదాలు మాత. మాత స్క్రీన్ షేర్ అవశ్యం వా? नापेक्षते नापेक्षते। अस्तु माता. उपमालङ्कारविषये सर्वेषां स्पष्टता अस्ति इति अहं चिन्तयामि. उपमा नाम उपमा इत्युक्ते सादृश्यम् अथवा समानधर्मं यत्र भवति तत्र उपमालङ्कारः इति. उपमान उपमेययोः साम्यं वर्णसाम्यं सादृश्यं समानत्वं यत्र भवति तत्र उपमालङ्कारः. ह्यस्तनदिने पठितम् अस्माभिः. तत्र उपमा द्विधा भवति, पूर्णोपमा लुप्तोपमा इति. पूर्णोपमा नाम उपमान उपमेय एवमेव साधारण इव शब्दाः यत्र भवन्ति तत्र पूर्णोपमा. तेषु चतुर्षु एकं वा द्वयं वा उत त्रयं वा यदि लुप्यते तत्र लुप्तोपमा इति. ह्यस्तनदिने एका पृष्टवती लुप्तोपमायाः उदाहरणं किमपि उच्यते वा इति. अवश्यं तत्र बहवः भेदाः सन्ति लुप्तोपमा विषये. तथापि एकं स्वीकृत्य उदाहरणत्वेन अहं प्रकटयामि. यथा विस्तृततया चर्चा भवति तदानीं सर्वेषु नाम वाचिकलुप्ता कथं भवति, धर्मलुप्ता कथं भवति इत्यत्र सर्वेषु विषयेषु प्रस्थापितुं शक्यते. इदानीं साधारणतया अलङ्काराणां विषये स्पर्शनं कुर्वन्तः स्मः इति हेतोः केवलं नाममात्रम् एकम् उदाहरणं मया उच्यते. वाक्यगत धर्मलुप्ता. वाक्यगत धर्मलुप्ता याः उदाहरणम् अहम् एकं वदामि. आकृष्ट करवालोऽसौ संपराये परिभ्रमन् प्रत्यर्धि सेनया दृष्टः कृतान्तेन समप्रभुः. आकृष्ट करवालः नाम स्वीकृत खड्गं यस्य अस्ति यस्य सविधे सः आकृष्ट करवालः. संपराये युद्धे रणे परिभ्रमन् रण प्रांगणे यः परिभ्रमति असौ सः प्रभुः नाम राजा प्रत्यर्धि सेनया शत्रुसेनेन कृतान्तेन समः. कृतान्तः इत्युक्ते यमः इत्यर्थः. सः कथमस्ति? यमेन सह अस्ति इति दृश्यते. प्रत्यर्दिनः सविधे खड्गं स्वीकृत्य अथवा तं पराजितवान् शत्रुसेना एव तत्र नास्ति. नाम सर्वान् मारितवान्, संहरणं कृतवान्. कृत्वा तस्मिन् प्राङ्गणे यदा अटति तं दृष्ट्वा सः कथमस्ति इत्युक्ते कृतान्तेन सह अस्ति समः.
यमेन सह यमेन समः दृश्यते तत्रस्थ प्रभुः यमवत् दृश्यते इत्यर्थः नाम वस्तुतः तत्र उपमान उपमेयः किं यमः अपि च राजा तेषु समानधर्मं किं भवति यमेव राज्ञेव भयङ्करत्वं वस्तुतः समानधर्मं भवति प्रभुं दृष्ट्वा सर्वे भयं प्राप्नुवन्ति सः विषयः वक्तव्यः सर्वान् संहरणानन्तरं तत्रस्थ प्रभुं वर्णयति सः कथमस्ति इति यमेन सदृशः अस्ति इति अनेन किं ज्ञायते अत्र भयङ्करत्वम् इति समानधर्मं यदस्ति तत् धर्मं न प्रकटितवन्तः न उक्तवन्तः तस्मात् धर्मलुप्तः धर्मलुप्तस्य उदाहरणमिदं प्रत्यर्थिसेनया दृष्टः कृतान्तेन समप्रभुः प्रभुः तत्रस्थ राजा कथमस्ति इत्युक्ते कृतान्तेन समः यमसदृशः अस्ति यमेव अथवा प्रभुं वा यमं वा दृष्ट्वा सर्वेपि भयं प्राप्नुवन्ति समानधर्मं यदस्ति तत्तु नोक्तवन्तः उदाहरणेऽस्मिन् अनेन कारणेन अत्र धर्मलुप्तस्य उदाहरणमिदम् एवमेव वाक्यलुप्तः अन्यत्र वाचकलुप्तः इव लुप्तः तथा बहवः भवन्ति भेदाः तथापि उदाहरणार्थम् एकं स्पर्शनं कृतवती स्पष्टं वा न वा ओके लुप्तोपमा विषये तथा मा चिन्तयन्तु वस्तुतः यथा विशिष्य अलङ्कार विषये पठामः तदानीं लुप्तोपमा विषये सम्पूर्णतया पठितुम् अवकाशः भवति इदानीं केवलम् अलङ्काराणां परिचयमात्रं पठन्तः स्मः तस्मात् तावत्पर्यन्तं मास्तु उपमा नाम किम् इत्यत्रैव दृष्टिः भवतु नाम उपमान उपमेयोः सादृश्यं यत्र भवति समानत्वं यत्र भवति तत्र उपमा अलङ्कारः इति मनसि संस्थापयन्तु तथैव अनन्वयः द्वितीयः अलङ्कारः उपमानत्वम् उपमेयत्वं च यत्र एकस्यैव वस्तुनः प्रतिपादयन्ति तत्र अनन्वयः आकाशः कथं भवति इत्युक्ते आकाशसदृशम् अन्यत् वस्तु नास्ति एव तस्मात् गगनं गगनाकारम् सागर सागरोपमा एवमेव राम रावणयोः युद्धं कथं भवति इत्युक्ते राम रावणयोः युद्धवदेव भवति उपमा उपमेययोः उपमान उपमेययोः यदि भिन्नत्वं भवति चेत् तत्र उपमालङ्कारः अभिन्नत्वं न भवति यत्र अभिन्नत्वं भवति तत्र अनन्वयालङ्कारः तदनन्तरम् उल्लेखः उल्लेखो
उल्लेखः इत्यर्थः। एकस्मिन् विषये कर्तृकः अनेकरूप आरोपः यत्र भवति तत्र उल्लेखः। एकः एव वस्तु भवति। यदि अहं पश्यामि मम एकम् अवगच्छति, यदि अन्या पश्यति तस्याः बुद्धौ अन्यत् गच्छति, यदि अपरा पश्यति सा अन्यदा चिन्तयति। तत्र उल्लेखः, उत्कृष्टकल्पनं यत्र भवति तत्र उल्लेखः। अर्थात् एकस्यैव वस्तुनः अनेकैः जनैः बहुप्रकारेण वर्णनं यत्र क्रियते तत्र उल्लेखालङ्कारः। स्पष्टं वा? उल्लेखः नाम उत्कृष्टकल्पनं। कविना यत् क्रियते तत् विशिष्टकल्पनं भवति। मत श्लोकं न दृश्यते मत एव उक्तं प्रदर्शनीयस्य अपेक्षा नास्ति इति। क्रमशः यदि वदामि चेत् तत्र प्रदर्शयन्ति।